जिनसुप्रभाताष्टकम विनिहित्यलोके विष्णुचतुर्मुखाद्या हमेति नास्ति परोत्र व्याजाजृंबित हमेतिस्ति परित्त जितवतस्तव सुप्रभातम्। गन्धर्वकिन्नरमहोरगदैत्यनाथ विद्याधरामरनरेन्द्रसमर्चिताग्रिः सङ्गीयते प्रतित तुम्बर नारदैश्च कीर्तिः सदैव भुवने मम सुप्रभातम् अज्ञानमोहतिमिरोगविनाशकस्य संज्ञानचारुकिरणावलिभूषितस्य भव्याम्बुजानि नियतं प्रतिबोधकस्य श्रीमज्जिनेन्द्रविमलं तव सुप्रभातं तृष्णाक्षुधा जननविस्मयरागमोह चिन्ताविषाद मदकेदजरारुजौगाः प्रस्वेद मृत्युरतिरोषभयानि निद्रा देहेन सन्ति हि यतस्तव सुप्रभातम् श्वेतातपत्रहरिविष्टरचामरौगाः भामाण्डलेन सह दुन्दुभि दिव्यभाषा शोकाग्रदेवकरविमुक्तसुपुष्पवृष्टि देवेन्द्रपूजित तवस्तव सुप्रभातं भूतं भविष्यदपि सम्प्रति वर्तमान द्रव्यं व्ययं प्रभवमुत्तममप्यशेषं त्रैलोक्यवस्तुविषयं सचिरोषमित्तं जानासि नाथयुगपत्तव सु प्रभातं स्वर्गापवर्गसुखमुक्तममव्ययं यत् तद्देहिनां सुभजतां विदधाति नाथ हिंसानृतान्यवनिता परऋक्षसेवा सत्याममेन हि यतस्तव सुप्रभातं संसारघोरतरवारिधि यानपात्र दुष्टाष्टकर्मनिकरेन्दनदीप्तने अज्ञानमूल मनसां विमलैकच्चुः श्रीनेमिचन्द्रयतिनायकसुप्रभातम् इति नेमिचन्द्ररचितं जिनसुप्रभाताष्टकं सम्पूर्णम्